కావాలి కదండి మాకు. నిన్న చెప్పుకున్నాం ఇవన్నీ కూడా మనం. అయినా ఈ అస్తు ఈ టేబుల్ Vidya Mahoday, I said first I made a statement in English, then I made a statement in Telugu. I said take any two sentences and then use these tva and tumun pratyayas. Okay. And make sense. Then you practice like that. That will improve understanding. But simple thing is tva pratyaya is anantaram. Deva. On the screen, Telugu lipi is there. That I am asking. No, whatever is there in Telugu lipi, that is there in Hindi also here down. Can you see that? Okay. But okay, not all the statements, but at least I have taken, for example, I have taken some 4 statements. So they are there already. They are there. So after the class, you can know them. Okay. For the sake of Rajyashri Mahodaye, I will repeat all these. Balakah pustakam pathati, tippaneem likhati. Balakah pustakam pathati, anantaram kim karoti? Pustakam tippaneem likhati. Balakah pustakam pathitva, tippaneem likhati. Balakah pustakam kimardham pathati? टिप्पणीं लेखितुं बालकः पुस्तकं पठति. लेखितुं. तदनन्तरं बालिका फलं खादति, जलं पिबति. खादति अनन्तरं पिबति. बालिका फलं खादित्वा जलं पिबति. बालिका फलं किमर्थं खादति? जलं पातुं फलं खादति. अस्तु. अनन्तरं सः उपनेत्रं धरति, पुस्तकं पठति. उपनेत्रं धरति अनन्तरं किं करोति? पुस्तकं पठति. सः उपनेत्रं धरित्वा पुस्तकं पठति. उपनेत्रं किमर्थं धरति? पुस्तकं पठितुं सः उपनेत्रं धरति. सा पुष्पं स्थापयति, प्रसादं स्वीकरोति. पुष्पं स्थापयति अनन्तरं किं करोति? पुष्पं स्थापयित्वा प्रसादं स्वीकरोति. पुष्पं किमर्थं स्थापयति? प्रसादं स्वीकर्तुं सा पुष्पं स्थापयति. अस्तु. सीता उपविशति, संस्कृतं पठति. सीता उपविश्य संस्कृतं पठति. सीता किमर्थम् उपविशति? संस्कृतं पठितुं सीता उपविशति. माता पात्रं प्रक्षालयति, भोजनं पचति. प्रक्षालयति अनन्तरं भोजनं पचति. प्रक्षालयित्वा भोजनं पचति. किमर्थं प्रक्षालयति? भोजनं पक्तुं माता पात्रं प्रक्षालयति. पुत्री आसन्दतः उत्तिष्ठति, जननीं पश्यति. पुत्री आसन्दतः उत्थाय जननीं पश्यति. पुत्री आसन्दतः किमर्थम् उत्तिष्ठति? जननीं द्रष्टुं पुत्री आसन्दतः उत्तिष्ठति. अस्तु. अग्रे गच्छामः. वर्णाः. पर्णस्य वर्णः हरितः, पताकायाः कषायः, नीलः, श्वेतः, कृष्णः, पाटलः, पीतः इति वर्णाः. अनन्तरं रुचयः. मधुरः, आम्लः, कटुः, लवणः, तिक्तः, कषायः इति. अस्तु. अनन्तरं समयः. वयं पठितवन्तः. सपाद, सार्ध, पादोन. तदनन्तरं वयं पठितवन्तः अधिक, ऊन इति. पञ्चाधिक अष्टवादनं, पञ्चोन अष्टवादनं.
दशाधिक पंचवादनम, दशोन पंचवादनम, विंशत्यधिक अष्टवादनम, विंशत्यून अष्टवादनम इति वयं पठितवन्तः। अनन्तरं विशेषण विशेष्य पदानां वयं पठितवन्तः। पुरातनं नूतनम् इति नपुंसकलिंग विशेषणमस्ति। तदनन्तरं पुरातनः नूतनः इति पुंलिंग विशेषणपदं। तदनन्तरं पुरातना नूतना इति स्त्रीलिंग विशेषणपदम्। अस्तु, अनन्तरं वयं पठितवन्तः बहु किञ्चित् इति। समुद्रे बहु जलम् अस्ति, चषके किञ्चित् जलम् अस्ति। बहु दूरम् अस्ति, किञ्चित् दूरम् अस्ति। बहु कालम् अस्ति, किञ्चित् कालम् अस्ति। बहु समयः अस्ति, किञ्चित् समयः अस्ति इति बहु किञ्चित् प्रयोगं भवति। दीर्घः ह्रस्वः इत्यपि वयं पठितवन्तः। दीर्घः ह्रस्वः पदद्वयमपि विशेषणपदानि। दीर्घः ह्रस्वः, दीर्घं ह्रस्वं, दीर्घा ह्रस्वा इति एतदपि विशेषणं भवति। उन्नतः वामनः इत्यपि विशेषणम्। उन्नतः वामनः, उन्नता वामना, उन्नतं वामनम् इति विशेषणं भवति। अस्तु, अनन्तरं स्थूलः कृशः इत्यपि विशेषणपदमस्ति। स्थूलं कृशं, स्थूला कृशा इति भवति। तदनन्तरं वयं पठितवन्तः ईदृशः, तादृशः, कीदृशः। अत्र ईदृशं, तादृशं, कीदृशं। तदनन्तरं ईदृशी, तादृशी, कीदृशी इति स्त्रीलिङ्गम्। अस्तु, अनन्तरमस्ति तुमुन् इति प्रत्ययं। वयम् इदानीमेव अभ्यासं कृतवन्तः। पुनः कर्तुम् इच्छन्ति वा? रामः पाठशालां गच्छति, पुस्तकं पठति। अस्तु, गृहिणी देवालयं गच्छति, दैवदर्शनं करोति। अस्तु, विशेषणक्रियापदानि शक्नोति। कारयानं चालयितुं शक्नोति, सः कारयानं चालयितुं शक्नोति। अहं कारयानं चालयितुं न शक्नोमि। शक्नुवन्ति, शक्नुमः। भविष्यत्कालः शक्ष्यति, शक्ष्यामि, शक्ष्यन्ति, शक्ष्यामः। भूतकालः शक्तवान्, शक्तवन्तः, शक्तवती, शक्तवत्यः इति विशेषक्रियापदं। शक्नोति इति विशेषक्रियापदम्। अस्तु, अनन्तर विशेषक्रियापदमस्ति तदनन्तरं नूतन पदस्य प्रयोगं कथमस्ति? किन्तु। धनम् अस्ति, किन्तु दानं न करोति। धनं नास्ति, किन्तु उद्योगं न करोति। दूरदर्शनम् अस्ति, किन्तु क्रिकेट क्रीडा न पश्यति इति किन्तु परन्तु इति पदस्य प्रयोगमस्ति। निश्चयेन इति अन्यत् अस्ति। वसन्तकाले निश्चयेन कोकिलः कूजति। अहं
निश्चयेन 10 दिन संभाषणा शिबिरानन्तरं संस्कृतं वदामि। प्रतिदिनं संस्कृतं वदामि निश्चयेन। वर्षाकाले अहं निश्चयेन छत्रं स्वीकरोमि। अस्तु। अनन्तरं वयं पठितवन्तः प्रायशः बहुशः। बहुशः इति हिंदी माध्यमे अपि अस्ति, तेलुगु माध्यमे अपि अस्ति। प्रायशः नास्ति, प्रायशः करोना विषाणुः जुलै मासतः गच्छति। अस्तु। प्रायशः अद्य हैदराबाद नगरे वृष्टिः भवति। प्रायशः वातावरण शाखायाः वार्तानुसारं भाग्यनगरे अद्य वृष्टिः आगच्छति। प्रायशः रैलुयानं त्वरया आगच्छति इति प्रायशः बहुशः। अपेक्षया। अपेक्षया इति वयं पठितवन्तः। तत्र अपेक्षया इति कंपैरिजन। कंपैरिजन इति अपेक्षया। अस्तु। रामस्य अपेक्षया लक्ष्मणः बाणं चालयितुं सम्यक् चालयितुं न शक्नोति। अपेक्षया। हेममालिनी महोदयाः अपेक्षया मम पुत्री नृत्यं सम्यक् न करोति। दुर्योधनस्य अपेक्षया भीमः उत्तमं गदायुद्धं करोति इति अपेक्षया। किल खलु अन्ते प्रयत्नं कुर्मः समयं मिलति चेत्। इव अपि कंपैरिजन एव, किन्तु इव इति उपमालङ्कारः। अलङ्कारशास्त्रे इव इति पदम् पदप्रयोगं भवति चेत् उपमालङ्कारः इति। अत्र इव रामस्य मुखं चन्द्रबिम्बम् इव सुन्दरम् अस्ति। बालिकायाः मुखं चन्द्रबिम्बम् इव सुन्दरम् अस्ति। राक्षसस्य मुखं कालरात्रि इव कृष्णवर्णीयम् अस्ति। इव इति। माला मयूरी इव नृत्यं करोति इति। सा पीटी उषा इव धावति। विशेषण विशेष्य भावः सुन्दरः रामः। वयं पुनस्मरणमपि कृतवन्तः। एकं पुस्तकम्, एकः बालकः, एका बालिका इति वयं पुनस्मरणमपि कृतवन्तः। ह्यः पुनस्मरणं कृतवन्तः। एवमेव विशेषण विशेष्य भावः सुन्दरः रामः, सुन्दरी सीता, सुन्दरं पुष्पम्। उत्तमः बालकः, उत्तमा बालिका, उत्तमं पुस्तकम् इति। अत्र विशेषणं विशेष्यपदस्य वचनं लिङ्गम् अनुसरति। वचनस्य लिङ्गस्य अनुसरणं करोति इति सूत्रम्। अत्र विशेष्यपदं पुंलिङ्गं चेत् विशेषणमपि पुंलिङ्गं भवति। विशेष्यपदं स्त्रीलिङ्गं चेत् विशेषणमपि स्त्रीलिङ्गं भवति। नपुंसकलिङ्गं चेत् नपुंसकलिङ्गं भवति इति। सरलः पाठः, सरला परीक्षा, सरलम् उत्तरम्। निपुणः निपुणा निपुणं, कोमलः कोमला कोमलं, चतुरः चतुरा चतुरं, विशालः विशाला विशालं, समर्थः समर्था समर्थम् इति वयं
पठितवन्तः। बन्धुवाचकशब्दानि सुलभमेव। जनकः, जननी, अनुजः, अग्रजः, अनुजा, अग्रजा, पितामहः, पितामही, मातामहः, मातामही, मातामहः इति बन्धुवाचकशब्दानि अस्तु। नूतनपाठं पठामः। किमपि अनुमानं वा सन्देहं वा अस्ति चेत् कृपया पृच्छन्तु, नो चेत् अग्रे गच्छामः। महोदय, बहु किञ्चित् ते पदानि लिङ्गम् अनुसरति वा? अवश्यम् अनुसरति, किन्तु किञ्चित् कष्टमस्ति। अतः एव 10-दिन-सम्भाषणाशिबिरे नास्ति। अत्र परीक्षालेखनसमये अस्ति। किञ्चित् विशेषरूपेण पठनीयं भवति। अस्तु। अत्र उदाहरणार्थं बहु इति पदमस्ति। अत्र बहुवचनं पुष्पाणि, अत्र बहूनि पुष्पाणि इति भवति। पुरुषाः, बहवः पुरुषाः इति परिवर्तनम् आगच्छति। एवं सुलभतया अहं वदामि, किन्तु बहु अस्ति। एतत् स्वल्पं नास्ति, अत्यधिकमस्ति। अत्यधिकविवरणम् आवश्यकम्। अतः एव 10-दिन-सम्भाषणाशिबिरे नास्ति। किञ्चित् अपि एवमेव। किम् इति नपुंसकलिङ्गं, किञ्चित् नपुंसकलिङ्गम् अस्ति। नो चेत् कश्चित्, कः चित् अपि अस्ति। एवमेव काचित् स्त्रीलिङ्गम्। बहुवचनं चेत् कः चित् बहुवचनं कच्चित्, केचित्। केचित्, केचित्, कः बहुवचनं के। के। एवमेव किं बहुवचनं कानि, कानिचित्। कानिचित्, का बहुवचनं काः, काः, काश्चित्। काचित्, काश्चित् काश्चित्। विसर्ग अस्ति खलु, काश्चित् इति परिवर्तनमपि प्राप्नोति। अस्तु, धन्यवादः। इतः पूर्वम् अन्य कोऽपि अनुमानम् अस्ति वा? अस्तु, नूतनपाठं पठामः। इतः पूर्वम्, इतः परम्। अत्र पदम्, एतत् पदम् एव निर्देशं करोति। पूर्वम् इति पूर्वकाले, व्यतिरेकपदमस्ति परम् इति। इतः पूर्वम्, इतः वयं जानीमः, इतः पुरुषः, इतः देवालयं गच्छति इति। इतः, इतः पूर्वम्। इतः पूर्वं सप्तमकक्षायां बालकः पठितवान्। इतः परं नवमकक्षायां पठिष्यति। इतः पूर्वम्, इतः परम्। इतः पूर्वं बालकः मूर्खः आसीत्, भूतकालः। इतः परं बुद्धिमान् भविष्यति। इतः पूर्वं कोकटपल्ली ग्रामः आसीत्। इतः पूर्वं कोकटपल्ली ग्रामः आसीत्। इतः परं नगरं भविष्यति इति। इतः पूर्वम्, इतः परं, भूतकालं भविष्यत्कालम्। इतः पूर्वम् अहं संस्कृते सम्भाषणं न कृतवान्। इतः परम् अहं संस्कृते
अवश्यं सम्भाषणं करिष्यामि इति इतः पूर्वम् इतः परम्। अस्तु, अवगतं वा? अवगतं चेत् शीघ्रम् आगच्छन्तु, वाक्यं वदन्तु। इतः पूर्वम् अहं न ध्यातवान्। इतः परम् अहं अहं दास्यामि। ध्यातवती, ध्यातवान् नास्ति, ध्यातवती स्त्रीलिङ्गम्। अस्तु, अनन्तरं इतः पूर्वं सः रोदिति रुदितवती। इतः परं सः न रुदिष्यति, अस्तु न रोदिष्यति। अस्तु, चिन्ता नास्ति। अन्य कोऽपि, अन्य कापि? अनुराधा महोदय। इतः पूर्वं संस्कृतसम्भाषणं कष्टमस्ति, उत्तमं। कष्टं भवति। इतः परं संस्कृतभाषणं सरलम् अस्ति। उत्तमम्, अस्तु, उत्तमं महोदय। ज्योत्स्ना महोदय। आम्, माधवी। इतः पूर्वम् अहं देवं न नतवती। इतः परम् अहं नम्स्यामि। इतः पूर्वम् अहं भगवद्गीता पठितवती। इतः परम् अहम् अन्य कोऽपि पुस्तकं पठिष्यामि। पुस्तकं, कोऽपि पुस्तकं वा? पुस्तकं नपुंसकलिङ्गम्। अन्यः नपुंसकलिङ्गं किम्? नपुंसकलिङ्गं किम्? अन्य कापि न, किमपि, अन्य किम् अपि पुस्तकं पठिष्यामि। अन्य किम्? कः पुंलिङ्गं, का स्त्रीलिङ्गं, किं नपुंसकम्? अत्र किमपि, कोऽपि, कः अपि, कः अपि, कोऽपि। మనం ఇప్పుడే का अपि, कापि, स्त्रीलिङ्गं कापि, किमपि। किमपि पुस्तकं पठिष्यामि। उत्तमं। विद्या महोदय। इतः पूर्वम् अहं संस्कृतपुस्तकम् अध्ययने न आनीतवती। अतः परम् अहं संस्कृतपुस्तकम् आनेष्यामि। नकारः नास्ति महोदय, एतत् नास्ति खलु? तत्र अस्ति नकारः, एतत् नास्ति। आनेष्यति, आनेष्यति। अस्तु अस्तु, उत्तमं, धन्यवादः। अन्य कापि, कोऽपि किमपि वक्तुम् इच्छति वा? इतः पूर्वं सीता पठितवती। इतः परं सीता पाठयिष्यति, पाठयति। उत्तमम्, अत्युत्तमम्। आशा शर्मा महोदय। क्षम्यताम्, अन्म्यूट् करोतु महोदय। इतः पूर्वम् अहं सेलं नगरे वसितवान्। इतः परः अहं भाग्यनगरे
व- वसिष्यामि वसिष्यति वसिष्यामि वसिष्यामि इतः परः अहं भाग्यनगरे वसिष्यामि उषितवती उषित सितवती नास्ति उषितवती राजश्री महोदय इतः पूर्वं सीता गीतवती इतः परं सीता न गास्यति अस्तु न गास्यति उत्तमं चिन्ता नास्ति अस्तु संख्याः तु अभवत् एव विशेषण विशेष्ययोः पुनः आगच्छति अत्र किञ्चित् ध्यानं ददातु kindly don't write any notes listen to me carefully if you listen to me it is very simple and if you start writing notes then you will miss it astu until now what we have studied was visheshanam will follow visheshyam will follow linga vachana and here in this lesson not only linga vachana but it follows otherwise also udaharanartham Ramah Sitam Parinayati अस्तु अत्र सीता नास्ति चिन्तयन्तु सीतायाः विशेषणं वदतु एकं विशेषणं सीता सुन्दरी सीता सुन्दरी सीता अस्ति इति विशेषणम् अत्र सीता अस्ति विशेष्यं सीता इति अस्ति अतः सुन्दरी सीता अस्ति सुन्दरी सीता मिथिला नगरे अस्ति इति किन्तु अन्यत् प्रयोगं किं रामः सीतां परिणयति स्मरति वा do you remember that usage रामः सीतां परिणयति अत्र सुन्दरी किं भवति रामः सुन्दरीं सीतां मिथिला नगरे विवाहं करोति विवाहं कृतवान् अत्र सीतां परिणयति अतः सुन्दरीं सीतां परिणयति अस्तु अन्यत् उदाहरणं स्वीकुर्मः मम ग्रामे उत्तमः देवालयः अस्ति उत्तमः देवालयः नो चेत् सुन्दरः देवालयः अस्ति अर्चकः देवालयं गच्छति do you remember that अर्चकः देवालयं गच्छति अर्चकः सुन्दरं देवालयं गच्छति अर्चकः उत्तमं सुन्दरं देवालयं गच्छति कारणं किम् अत्र विशेष्यपदं देवालयम् इति अस्ति अतः विशेषणमपि उत्तमं सुन्दरं देवालयं गच्छति इति नो चेत् मम ग्रामे सुन्दरः उत्तमः देवालयः अस्ति इति अवगतं वा देवालयः शब्दं नपुंसकलिङ्गं वा महोदय या पुंलिङ्गं वा You did not come for that class.
I think. Were you there? आम् महोदय. If you are there, I said Purushaha Vruksham Kartayati. Do you remember this statement? आम् महोदय. Vrukshaha Pumlingam. वृक्षम्. Vruksham Kartayati. Mahila Vidyalayam Gachati. Samanyataya Verb before. Uttamaha Vidyalayah Asti. Shunoti Mahodaya. Just listen to me, okay? You will understand. Uttamaha Vidyalayah Dehali Nagare Asti. Kintu atra aham Vidyalayam Gachami. Ataha Uttamam Vidyalayam Gachami. Archakaha Pujam Karoti. Archakaha Pujam Karoti. Atra Visheshana Padani Yojayatu. Archakaha Uttamam Rudram Pujam Karoti. Astu. Anyat udaharanam svikurmah. Dasharadhasya putraha Ramaha asti. Asit. Dasharadhasya putraha Ramaha asit. Astu. Atra Raghuvamshasya Dasharadhasya putraha Ramaha asit. Raghuvamshaha iti Visheshanam. Dasharadhasya Visheshanam asti. Raghuvamshasya Dasharadhasya iti. Anyat udaharanam swikarotu. Unnataha Vrukshaha Aranye asti. Kintu Purushaha Unnatam Vruksham Kartayati. Iti Parivartanam Prapnoti. Anyat udaharanam. Haste Chashakaha asti. Haste Chashakaha asti. Atra haste hastaha Visheshanam kim vaktum shaknumaha. Haste. No, hastaha iti padasya Visheshanam. कोमलः हस्तः. दीर्घः Dirghaha Komalaha Hastaha Asti. Mama Hastaha Komalaha Dirghaha Asti. Atra Visheshanam. Mama Komale Dirghe Haste Chashakaha Asti. Evam bhavati. Atra Haste iti. Ataha Visheshana padamapi Komale Dirghe Haste Chashakaha Asti. Avagatam va? Na avagatam va? Astu. Etadeva ekavaram atra Visheshana udaharana vakyani santi ekavaram pashyamaha.
उत्तमः रामभक्तः आञ्जनेयः देवालयं गच्छति। अत्र देवनागरीलिप्याम् उत्तमः रामभक्तः आञ्जनेयः लङ्कानगरं गतवान्। उत्तमं रामभक्तं आञ्जनेयं लङ्किणी निरोधितवती। उत्तमं रामभक्तं आञ्जनेयं लङ्कानगरे लङ्किणी निरोधितवती इति वक्तव्यम्। अनन्तरं महोदय अत्र निरोधितवती वा निरोधितवान् वा? निरोध क्रिया कः कृतवान्, का कृतवती? లంకిని వా? ఓకే. लङ्किणी అతః కృతవతి. అంటే ఈవెన్ పెద్ద పెద్ద వాక్యాలు చెప్పినప్పుడు కూడా అక్కడ కర్త ఏది? ఇప్పుడు పెద్ద వాక్యం మనకి వి నీడ్ నాట్ హ్యావ్ ఎ లాంగ్ సెంటెన్స్. లంకిణి నిరోధితవతి, లంకిణి కం నిరోధితవతి, ఆంజనేయం ఆంజనేయం నిరోధితవతి. ఆంజనేయः कीदृशः अस्ति? उत्तमम् अस्ति, उत्तमः अस्ति, रामभक्तः अस्ति। अतः उत्तमं रामभक्तम् आञ्जनेयं लङ्कानगरे सीतामाता दृष्टवती. दृष्टवती इत्यर्थमस्ति, दृष्टवती। नो चेत् लङ्किणी निरोधितवती। अस्तु। प्राचीनः देवालयः मम ग्रामे अस्ति। देवनागरीलिप्याम् अस्ति। अत्र महिला प्राचीने देवालये मम ग्रामे प्रदक्षिणं करोति। अत्र प्रदक्षिणं करोति, कुत्र प्रदक्षिणं करोति? देवालये प्रदक्षिणं करोति। देवालयः कुत्र अस्ति? मम ग्रामे अस्ति। देवालयः कीदृशः अस्ति? प्राचीनः अस्ति। अतः महिला प्राचीने देवालये मम ग्रामे प्रदक्षिणं करोति। अस्तु। अनन्तरम् अद्य शुभं शोभनं मुहूर्तम् अस्ति इति। मुहूर्तं कीदृशम् अस्ति? शोभनम् अस्ति। शुभं शोभनं। शुभम् अस्ति, शोभनम् अस्ति। अत्र विवाहः शुभे शोभने मुहूर्ते कुर्मः। विवाहः कारणं किम्? अत्र विशेष्य पदं मुहूर्तः मुहूर्ते इति परिवर्तनं प्राप्तवती। अतः विवाहः शुभे शोभने मुहूर्ते कुर्मः इति। अस्तु, अवगतं वा? हरि ओम्। अत्र वयं पठितवन्तः विशेषण विशेष्य पदानि। सुन्दरः, निर्मलः, शूरः, वीरः, धीरः एवं पदानि स्वीकृत्य अभ्यासं कुर्वन्तु। ततः किञ्चित् किञ्चित् सुलभं भवति। अस्तु, अग्रे गच्छामः। अस्तु, एतत्तु सुलभमस्ति। बहिः अत्र तु पूर्णं रिक्तम् आगच्छति। इतोपि नास्ति, कुत्र गतवती? अस्तु अस्तु, अत्र नास्ति, किन्तु अस्तु अस्ति। बहिः अन्तः इति। अत्र बहिर्भूमि इति पदमस्ति, अन्तःपुरम् अपि पदमस्ति। प्रकोष्ठः, प्रकोष्ठस्य अन्तः
किं किम् अस्ति अत्र पश्यन्तु प्रकोष्ठस्य अन्तः किं किम् अस्ति कः कः अस्ति शिक्षिका अस्ति वाक्यं वदन्तु एतदेव अभ्यासं खलु अभ्यासं करणीयं चेत् सम्पूर्णवाक्यं वक्तव्यम् प्रकोष्ठस्य प्रकोष्ठे अन्तः शिक्षिका अस्ति उत्तमं प्रकोष्ठस्य अन्तः बालकः अस्ति अस्ति उत्तमं पुस्तकानि प्रकोष्ठस्य सन्ति अन्तः पुस्तकानि सन्ति उत्तमं प्रकोष्ठस्य अन्तः पुस्तकानि सन्ति अनन्तरं प्रकोष्ठस्य अन्तः फलकम् अस्ति उत्तमं फलकं मापिका लेखनी सम्मार्जनी स्यूतः घटी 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 स्यूतः च पुष्पदानि आम् अस्ति अस्ति वा सन्ति वा अस्ति पुष्पदानि अस्ति अस्तु अनन्तरं प्रकोष्ठस्य अन्तः पुष्पदानि अस्ति घटी अस्ति चित्र पाठशालायाः बहिः किमस्ति पाठशालायाः बहिः बस् वाहनमस्ति बहिः छात्रा अस्ति बहिः वृक्षम् अस्ति पाठशालाः बहिः वृक्षः अस्ति वृक्षः अस्ति उत्तमं बस् यानमस्ति छात्राः सन्ति छात्रा पाठशालाः बहिः छात्राः सन्ति पाठशालायाः बहिः पाठशालायाः बहिः छात्राः सन्ति छात्राः सन्ति क्षम्यतां माधवी अनम्यूट् करोतु पाठशालायाः बहिः बस् यानम् अस्ति बस् यानम् अस्ति अस्तु अनन्तरं नूतनपाठं पठामः रिक्तं पूर्णम् इत्यपि कष्टं नास्ति रिक्तस्थानं रिक्त किमपि वाक्य पदं वदतु तेलुगु माध्यमे रिक्तहस्तालु रिक्तहस्तः रिक्तहस्तः अत्र रिक्तचषकः अस्ति रिक्तचषकः पूर्णचषकः जलस्य पूर्णचषकः अस्तु रिक्त आसन्दः पूर्ण आसन्दः अत्र पुरुषः उषितवान् अतः पूर्ण आसन्दः रिक्तहस्तः रिक्तहस्तं पूर्णबिम्बम् पूर्णबिम्बम् इति रिक्तपत्रं पूर्णपत्रं रिक्तपत्रं पूर्ण रिक्तपेटिका पूर्णपेटिका वस्तूनि सन्ति पेटिकायाम् अतः पूर्णपेटिका इति रिक्तमार्गं पूर्णवृक्षः रिक्तलोकयानं पूर्णरेलुयानम् पूर्णरेलुयानम् इति अस्तु इतोपि महोदय रिक्ता रिक्तम् इति आगच्छति वा विशेषणमेव वा? विशेषपदानि विशेषणं विशेषणमेव रिक्तः रिक्तं रिक्ता इति पूर्णं पूर्णः पूर्णा इति अपि आगच्छति धन्यवादः इतोपि इतोपि इति पदस्य किञ्चित् सम्भाषणा अस्ति अत्र पश्यामः सम्भाषणा किम् अस्ति पुरुषः
अल्पाहारशालां गच्छति। पुरुषः अल्पाहारशालां गच्छति। तत्र सः वदति, सः उपविशति। अल्पाहारशालां महिला अस्ति, सा पृच्छति, जलम् आवश्यकं वा महोदय इति। पुरुषः वदति, आम् आवश्यकम् इति पुरुषः वदति। तदनन्तरं महिला जलं ददाति। जलं ददाति, अनन्तरं पुनः पृच्छति, इतोपि जलम् आवश्यकं वा महोदय? पुरुषः वदति, न पर्याप्तं। पर्याप्तं स्मरति वा? पर्याप्तं, जलम् अधिकं न आवश्यकम्। इतोपि जलम् आवश्यकं वा? न आवश्यकं, पर्याप्तम् इति वदति। अहं संस्कृतं जानामि। उदाहरणवाक्यम्, इतोपि ज्ञातुम् इच्छामि, इतोपि पठितुम् इच्छामि। अहं संस्कृतं किञ्चित् एव जानामि, इतोपि पठितुम् इच्छामि। आञ्जनेयः रामनामस्मरणं करोति, इतोपि स्मरणं करोति। मम पुत्रः पिज्जां खादति, इतोपि खादितुम् इच्छति। गृहिणी पाकं पचति, इतोपि पाकं कर्तुम् इच्छति। अस्तु, इतोपि अवगतं वा? अवगतं चेत् कृपया वाक्यं वदन्तु। शीघ्रं शीघ्रम् अग्रे गच्छामः। ज्योत्स्ना महोदय। अहम् एकं फलं खादितवती, इतोपि फलं खादितुम् इच्छामि। खादितुम् इच्छामि। सुवर्चला महोदय। खादितुम् इच्छामि। सुवर्चला महोदय। आम्, अहं पाठं पठामि, इतोपि पठितुम् इच्छामि। माधवी। अहं देवालयतः चालितवती, इतोपि चलितुं न शक्नोमि। चलितुं वा चालितुं वा? अहं अस्तु, अत्र चालितवती इति भवती उक्तवती। चालितवती चलितवती। चलितवती। अस्तु अस्तु, तत् सम्यक्। अनन्तरम् अहं फलरसं पिबामि, इतोपि पातुम् इच्छामि। उत्तमम्। राजश्री महोदय। మా అర్థం కాలేదా మీకు? बालिका मधुरं खादति, इतोपि मधुरम् आवश्यकम्। अस्तु, उत्तमम्। अस्तु, अनन्तरं इत्युक्ते अनन्तरं पश्यामः। आरम्भे अन्ते। अस्तु, आरम्भे अन्ते इति नूतनमस्ति। पुरुषः मार्गस्य आरम्भे अस्ति। मार्गस्य अन्ते कः अस्ति? देवालयम् अस्ति। देवालयः अस्ति। అక్కడ
అంటే సాధారణంగా నార్మల్లీ ద మిస్టేక్ we make when we are learning Sanskrit is దేవాలయం అస్తి నా. మనం అస్తి నాస్తి, when we have seen that screen, we never said దేవాలయం అస్తి, we said దేవాలయః అస్తి, విద్యాలయః అస్తి. అత్ర అస్తి వచ్చినప్పుడు పుంలింగ పదమేవ పరివర్తనం నా ప్రాప్నోతి, స్త్రీలింగ పదం అపి పరివర్తనం నా ప్రాప్నోతి, నపుంసకలింగ పదమపి పరివర్తనం కిమపి పరివర్తనం నా ప్రాప్నోతి. పుష్పం అస్తి, పురుషః అస్తి, దేవాలయః అస్తి, చిత్రం అస్తి, అంకనీ అస్తి, లేఖనీ అస్తి. ఏవమేవ కిమపి భవతు. అత్ర రక్తవర్ణ లేఖనీ అస్తి, దేవాలయః అస్తి इति वक्तव्यम्. अस्तु. अनन्तरम् अन्ते आरम्भे दशदिन सम्भाषणाशिबिरस्य आरम्भे किं कुर्मः, वर्गस्य आरम्भः किं कुर्मः, वर्गस्य अन्ते किं कुर्मः, वदन्तु. वर्गस्य आरम्भे रा- ध्येयमन्त्रं पठतु. पठामः. प्रश्न अस्ति किं कुर्मः, पठामः. अन्ते अन्ते एकतामन्त्रं पठामः. पठामः. उत्तमम्. अस्तु. किमपि कूचिपूडी नृत्यकार्यक्रमस्य आरम्भे किं भवति, अन्ते किं भवति, जानाति वा? वदन्तु. नमस्कारः करोतु. सम्पूर्णवाक्यम् आवश्यकं महोदय. कूचिपूडी कार्यक्रमस्य आरम्भे आरम्भे च अन्ते नृत्यकारः नमस्कारः करोति. एवं नास्ति. आरम्भे गणेशवन्दना अस्ति. गणेशवन्दनं भवति. अन्ते अन्ते किं भवति? धन्यवादः. मङ्गलगीतं भवति. अस्तु, उत्तमम्. अनन्तरम् अस्तु, अग्रे गच्छामः. अन्ते आरम्भे एवमेव, कष्टं नास्ति. कार्यक्रमस्य आरम्भे दीपप्रज्वलनं भवति. कार्यक्रमस्य अन्ते धन्यवादसमर्पणं भवति. हस्तस्य अन्ते नखः अस्ति. भारतस्य आरम्भे हिमालयः अस्ति, अन्ते कन्याकुमारी अस्ति इति. अस्तु. अनन्तरं चेत् नो चेत् इति. पाठशालस्य आरम्भे घण्टानादम् अस्ति, अन्ते सः घण्टानादम् अस्ति. जनगणमनगीतं गायन्ति. अस्तु, उत्तमम्. चेत् नो चेत्. चेत् इति धनम् अस्ति चेत्
किं करोमि दानं करोमि दानं दानं करोमि दानं करोमि नो चेत् किं करोमि उद्योगं करोमि करोमि धनम् अस्ति चेत् दानं करोमि नो चेत् उद्योगं करोमि अनारोग्यम् अस्ति चेत् अनारोग्यम् अस्ति चेत् औषधं स्वीकरोमि नो चेत् कार्यालयं गच्छामि रात्रि समये बुभुक्षा अस्ति चेत् भोजनं खादामि नो चेत् क्षीरं पिबामि आगच्छन्तु वाक्यं वदन्तु सुलभमेव सन्देहः अस्ति चेत् प्रश्नं पृच्छतु उत्तमं नो चेत् अग्रे गच्छामः उत्तमं सन्देहः अस्ति चेत् पृच्छन्तु नो चेत् अग्रे गच्छामः नूतनपाठं पठामः उत्तमम् ज्योत्स्ना महोदय आशा शर्मा महोदय विद्या महोदय वक्तुम् इच्छति चेत् कृपया शीघ्रं शीघ्रं वदन्तु वृष्टिः आगच्छति चेत् छत्रं स्वीकरोमि नो चेत् न स्वीकरोमि न स्वीकरोमि उत्तमम् अत्र चेत् नो चेत् पदद्वयस्य उपयोगं न आवश्यकम् वृष्टिः आगच्छति चेत् छत्रं स्वीकरोमि एवं तावदेव नो चेत् न आवश्यकम् अत्र नो चेत् इति न वक्तव्यम् अस्तु छत्रं स्वीकरोमि नो चेत् न स्वीकरोमि तत्तु वक्तव्यं न आवश्यकम् अस्तु फलानि सन्ति चेत् फलरसं पिबामि नो चेत् जलं पिबामि अस्तु अनन्तरं विद्युत्कोशः अस्ति चेत् करदीपः ज्वलति इन्धनम् अस्ति चेत् कारयानं चलति पुनः पूरणी नास्ति चेत् लेखनी न चलति अस्तु आरोग्यम् अस्ति चेत् गृहकार्यं करोमि उत्तमम् इतोपि उत्तमवाक्यमस्ति अनारोग्यम् अस्ति चेत् अपि गृहकार्यं न करोमि गृहिणी कार्यं करोति आरोग्यम् अस्ति चेत् अपि संस्कृतगृहकार्यं न करोति अस्तु धन्यवादः दीपम् अस्ति चेत् अन्धकारं भवति नो चेत् दीपम् अस्ति चेत् अन्धकारं भवति वा नो चेत् अन्धकारं you need not sit మీరు వాక్యం మధ్యలో తినేస్తున్నారండి మీరు దీపం అస్తి చేత్ దీపः अस्ति चेत् प्रकाशम् आगच्छति नो चेत् अंधकारः भविष्यति नो चेत् अंधकारं మీరు వాక్యాన్ని దృఢంగా ధైర్యంగా తప్పులు చెప్పాలి పర్వాలేదు అసలు మీరు మాట్లాడకనే పోతే తప్పులు ఎలా తెలుస్తాయి ఎట్లా సరి చేయాలి ఎలా తెలుస్తుంది అందుకని ధైర్యంగా మాట్లాడండి ఏం పర్వాలేదు ఇక్కడ అందరం నేర్చుకునే వాళ్ళని అస్తు धन्यवाद हस्ते लेखनी अस्ति चेत् पुस्तकं लिखति
उत्तमम्। मम पुत्री सर्वदा हस्ते पुस्तकं लेखनी अस्ति चेत् लेखनमेव करोति। मम पुत्री सर्वदा समयम् अस्ति चेत् क्रीडति, सर्वदा क्रीडति। मम पुत्री समयः अस्ति चेत् क्रीडति। तदनन्तरं वारम् इति नूतनपदम्। अत्र वारम् इति हिंदी माध्यमे अपि अस्ति वा? रविवासरे सोमवासरे वा? रविवार सोमवार इति किन्तु अत्र संस्कृतमाध्यमे वारम् इति अस्ति। वारम् इति भिन्न अर्थम्। अत्र रविवारं सोमवारं मंगलवारं बुधवारं दोषं वा नास्ति। संस्कृतमाध्यमे अपि वारम् अस्ति, चिन्ता नास्ति। किन्तु अत्र वारम् इति पदस्य अर्थं भिन्नम् अस्ति। अस्तु, पश्यामः। अहं योगाभ्यासं प्रातःकाले करोमि। प्रातःकाले एकवारं करोमि। किन्तु दन्तधावनं प्रातःकाले एकवारं, सायंकाले एकवारं, रात्रिसमये एकवारम्। अतः द्विवारं दन्तधावनं करोमि। सन्ध्यावन्दनं प्रातःकाले एकवारं, मध्याह्नकाले एकवारं, सायंकाले एकवारं। प्रतिदिनम् अहं सन्ध्यावन्दनं त्रिवारं करोमि। अहं प्रातःकाले अन्नं खादामि, मध्याह्नकाले अन्नं खादामि, त्रिवादने अन्नं खादामि, षट्वादने अपि अन्नं खादामि। अहं चतुर्वारं प्रतिदिनम् अन्नं खादामि। अनन्तरम् अहम् अमेरिकादेशं गतवान्। कतिवारं गतवान्? 1 2 3 4 5। अहम् अमेरिकादेशं 5 वारं गतवान्। अनन्तरं 6 वारं। कतिवारं? एकवारं। कतिवारं? 2 वारं। 6 वारं, 7 वारं, 8 वारं, 9 वारं, 10 वारं इति। 6 वारं। महोदय, एकः संशयः। आम्, अवश्यम्। 6 महिलाः या 6 महिलाः। 6 एव। पुरुषः 3 पुरुषाः 3 पुरुषाः। वी आर् कमिंग टू दैट। ओके, अस्तु। अत्र 6 वारं, 7 वारं, 8 वारं, 9 वारं, 10 वारम्। अस्तु। आञ्जनेयः, एकनिमेषम्।
धन्यवादः। अस्तु, एकवारं, द्विवारं, त्रिवारं, चतुर्वारं, पञ्चवारं, 6, 7, 8, 9, 10। अस्तु। आञ्जनेयः रामनाम जपं करोति। कतिवारं करोति? प्रतिदिनं कतिवारं करोति? एकवारं, कोटिवारं, बहुवारं हम्म? बहुवारं उत्तमं। बहुवारं किञ्चित् सम्यक् एव। अस्तु। वारं वारं करोति। अत्र सः नित्यं करोति। नित्यं पदस्य अर्थं किं? वारं वारं, बहुवारं नास्ति, वारं वारं करोति, वारं वारं करोति इति अत्र समाधानं। वारं वारं करोति इति। अस्तु। अनन्तरं नूतनपाठं पठामः। अतः यतः अपि अनन्तरं पठामः। यद्यपि तथापि। अत्र पुरुषः अनारोग्यबाधितः अस्ति। अनारोग्येन बाधितः अस्ति, किन्तु सः कार्यालयं गच्छति। सामान्यतया अनारोग्यम् अस्ति चेत् कार्यालयं न गच्छामः, किन्तु अत्र पुरुषः अनारोग्यपीडितः अपि कार्यालयं गच्छति। यद्यपि अनारोग्यम् अस्ति तथापि कार्यालयं गच्छति। अस्तु। यद्यपि पिपासा अस्ति, अद्य कार्तीकसोमवासरः, मम उपवासदिनम् अस्ति। यद्यपि पिपासा अस्ति तथापि जलं न पिबामि। कारणं किम्? अद्य मम उपवासदिनम् अस्ति। अतः यद्यपि पिपासा अस्ति तथापि जलं न पिबामि। अस्तु। बालकः निद्राम् अनुभवति। बालकः निद्राम् अनुभवति रात्रि समये, किन्तु किं करोति? यद्यपि निद्राम् अनुभवति तथापि बालकः पठनं करोति वा दूरदर्शनं पश्यति वा? दूरदर्शनं पश्यति। दूरदर्शनं पश्यति। यद्यपि निद्राम् अनुभवति तथापि बालकः दूरदर्शनं पश्यति। उत्तमबालकः पुस्तकं पठति। अस्तु। अनन्तरं यद्यपि धनम् अस्ति, बहुधनम् अस्ति, धनवान् महोदयः तु धनवान् अस्ति, कोटीश्वरः अस्ति। यद्यपि कोटीश्वरः अस्ति, बहुधनवान् अस्ति, तथापि महोदयः दानं न करोति। अस्तु। शिरोवेदना अस्ति। शिरोवेदना अस्ति, तथापि पठामि, संस्कृतपठनं करोमि। यद्यपि शिरोवेदना अस्ति तथापि
संस्कृत पाठस्य पठनं करोमि। अस्तु। यद्यपि धनम् अस्ति तथापि व्ययं न करोमि। धनव्ययं वृथा व्ययं न करोमि इति। अस्तु। अवगच्छति वा? आं महोदय। अस्तु, आगच्छन्तु। वाक्यरचनां कुर्मः। आगच्छन्तु, वाक्यरचनां करोतु। यद्यपि बुभुक्षा अस्ति तथापि भोजनं न करोमि। उत्तमम्। यद्यपि गृहे अतिथि आगच्छति तद्यपि अहम् अल्पोपहारं करोमि। पुनः वदन्तु महोदय। यद्यपि गृहे अतिथि आगच्छति तद्यपि अहम् अद्यपि नास्ति, कृपया पश्यन्तु। तदापि अहम् अल्पोपहारं करोमि। अत्रापि दोषमस्ति, अत्र दोषमस्ति, अत्र सम्यक् अस्ति। तथापि एतदेव सम्यक्, एतत् दोषमस्ति। अस्तु। अल्पाहारं न करोति। अल्पाहारं न खादति, न करोति। अस्तु। यद्यपि शुद्धं नास्ति तथापि संस्कृतेन वदामि। उत्तमम्। अस्तु। वदन्तु कृपया। यद्यपि वायुमालिन्यम् अस्ति तथापि अहं सायंकाले सायंकाले उत्तमं। मैदाने न गच्छामि। यद्यपि सीता सुन्दरा शाटिका अस्ति तद्यपि न धरति। पुनः वदन्तु। यद्यपि सीता सुन्दरा शाटिका अस्ति तथापि न धरति। न धरति। अस्तु, उत्तमं, सम्यक् एव। यद्यपि मधुरम् इच्छति तथापि न खादति। यद्यपि अहं वसामि तदापि संस्कृतं पठनं करोमि। महोदय शुद्धं वा? यद्यपि पुस्तकम् अस्ति तथापि न पठति। अस्तु, उत्तमम्।
अवगतं खलु? अग्रे गच्छामः वा? आम् महोदय। अस्तु। यः सः इति नूतनपाठम्। अत्र भवन्तः सर्वे करपत्रं पश्यति चेत् यदा तदा, यथा तथा, यद्यपि तदापि तथापि एवमेव या ता इति आगच्छति। एवमेव यः सः इत्यपि प्रयोगमस्ति। सः बालकः, सः बालकः। यः संस्कृत संभाषणं करोति सः संस्कृतविद्यालयस्य बालकः। यः युवकः ओलिम्पिक् क्रीडायां पदकं प्राप्तवान् सः तेलंगाणातः एव। यः ओलिम्पिक् क्रीडायां स्वर्णपदकं प्राप्तवान् सः तेलंगाणा प्रान्तीयः। यः रावणसंहारं कृतवान् सः कः? सः रामः। रामः। यः रावणसंहारं कृतवान् सः रावणः। यः कर्णस्य वधां कृतवान् सः कः? सः भीमः। అంటే మనకి कर्णस्य భారతం తెలియదు అన్నమాట. कर्णस्य अर्जुनः। अर्जुनः यः कर्णस्य वधं कृतवान् सः अर्जुनः। भारतदेशे यः उत्तमनायकः इति जनाः वदन्ति सः कः? नरेंद्र मोदी महोदय। नरेंद्र मोदी महोदयः। अस्तु। यः देशरक्षणं करोति सः कः? यः देशरक्षणं करोति सः सैनिकः। सैनिकः। सः सैनिकः। अस्तु। यः औषधं ददाति सः कः? सः वैद्यः। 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 सः वैद्यः। यः कर्षणं करोति सः कः? कर्षकः। कर्षकः। सः कर्षकः। यः पाठयति सः कः? सः सः शिक्षकः। शिक्षकः। सः शिक्षकः। एवमेव यः पालनं करोति सः कः? सा जननी। राजः। పాలకః. ఎవరో సహ అంటే జనని అన్నారు. అస్తు. యః సహ. అస్తు. అనంతరం అవగతం చేత్ కృపయా వాక్యం వదంతు.
यः वाहनं चालयति सः चालकः। उत्तमम्। यः प्रतिदिनं देवं स्मरति सः मोक्षं प्राप्नोति। उत्तमम्। यः नर्तनं करोति सः नर्तकी। यः गानं गायति सः गायकी। यः गायक पुनः वदन्तु। सः यः गानं गायति सः गायकः। गायकः पुंलिङ्गम्। यः पाकं पचति सः पाचकः। उत्तमम्। अस्तु, अनन्तरं स्त्रीलिङ्गं। सः पुंलिङ्गं, स्त्रीलिङ्गं किम्? सा सा इति स्त्रीलिङ्गम्। अत्र किम् आगच्छति? या यासा या यासा आगच्छन्तु, वाक्यं वदन्तु। या या नृत्यवती विद्यां सा मम सहोदरी। उत्तमं। या विद्यां ददाति सा सरस्वती। उत्तमं। या विद्यां ददाति सा सरस्वती। उत्तमम्। या पाठयति सा अध्यापिका। उत्तमं। या पाठयति सा अध्यापिका। उत्तमम्। या मम गृहं ह्यः आगतवती सा मम सहोदरी। आगच्छन्तु, शीघ्रं शीघ्रं। या निन्दति सः मम या निन्दति सा मम माता। एवं वा? या नृत्यति सा नर्तकी। उत्तमं। या नृत्यति सा नर्तकी। अस्तु, अनन्तरं अस्तु, अत्र या कष्टम् अनुभवति सा सम्पूर्णा भवति। उत्तमं। या कष्टम् अनुभवति सा सम्पूर्णा भवति, जीविते सम्पूर्णा भवति। उत्तमं। या नीला शाटिका धरति सा मम माता। उत्तमम्। अस्तु, या गच्छति सा मम पुत्री। उत्तमं। या पठति सा छात्रा। उत्तमं। या गृहकार्यं करोति सा महिला। उत्तमम्। अत्र एकं श्लोकं स्मरामः। या इति किमपि श्लोकं जानाति वा? या कुन्देन्दु सरस्वती। या देवी सर्वभूतेषु। या कुन्देन्दु तुषारहारधवला सा का? सा सरस्वती। सरस्वती। या शुभ्रवस्त्रान्विता सा का? सा सरस्वती। सा सरस्वती। अत्र या सा इति आगच्छति। अस्तु, या सा। अनन्तरं नपुंसकलिङ्गं। नपुंसकलिङ्गं किं भवति? सः, सा, यत् तत्। तत्। यत् यत् तत्।
आगच्छन्तु वाक्यं वदन्तु। आगच्छन्तु वाक्यं वदन्तु। यत्र नार्यास्तु पूजन्ते रमन्ते तत्र अत्र वा अत्र पदमस्ति यत् यद्भावं भवति तद् यत् गृहं मार्गस्य अन्तः अस्ति तत् मम गृहम्। यत् मधुरम् अस्ति तत् फलम्। उत्तमम्। यद्भावं तद्भवति। सम्यक् एव। यद्भावं मनसि यत् यत् भावं मन्दिरम् अस्ति तत् मम गृहम्। महोदय पुनः वदन्तु। पुनः वदन्तु महोदय कृपया। अस्तु यत् मनसि भावं वयं प्राप्नुमः यत् भावं तदेव भवति तदेव भविष्यति। अत्र मनसि दुर्भावं भवति चेत् तद्भवति। तदेव भवति। उत्तमभावं भवति चेत् तदेव भवति। यद्भावं तत् भवति इति यत् तत्। अनन्तरमस्ति तत्र। यत्र तत्र। आगच्छन्तु वाक्यं वदन्तु। यत्र नार्यास्तु पूजन्ते तत्र देवताः। ते तत्र देवताः। पुनः वदन्तु विद्या महोदय। यत्र नार्यस्तु पूजन्ते रमन्ते तत्र देवताः। రమంతే తత్ర దేవతాః. ఎందుకని సగం మింగేసి మాట్లాడతారు? వై కాంట్ యు మేక్ ద స్టేట్మెంట్ క్లియర్ అండ్ క్రిస్టల్ క్లియర్? ఎందుకంటే మనం తెలుసుకునే వెన్ వీఆర్ లెర్నింగ్ సంథింగ్ we learn just like that. We don't really get into the details of that. Naryastu pujante. अत्र पदद्वयम् अस्ति नार्यास्तु. किं पदानि तत्र? विद्या महोदय। नार्यास्तु इति पदद्वयम्। आं महोदय। किं पदानि तत्र? नारी अस्तु। अस्तु। नारी अस्तु। तत्र क्रियापदं किम्? यत्र नार्यास्तु पूज्यन्ते तत्र देवताः। महोदय जस्ट 1 मिनिट। यत्र नार्याः पूज्यन्ते रमन्ते अत्र क्रियापदं किं महोदय? रमन्ते अनन्तरं पश्यामः। पूजन्ते एकवचनं वा बहुवचनं वा? पूज्यन्ते इति एकवचनं वा बहुवचनं वा? बहुवचनं। यत्र नार्यः नारी नार्यः। नारी बहुवचनं किम्? नार्यः। यत्र नार्यः तु पूज्यन्ते। यत्र नार्यस्तु पूज्यन्ते दीर्घं नास्ति।
यत्र नार्यस्तु पूज्यन्ते तत्र रमन्ते रमन्ते देवताः। रमन्ते बहुवचनं, रमते रमन्ते, देवताः बहुवचनं। अस्तु, అంటే whatever we say, try to get all the words correctly, and if you know it once, you will know so many times afterwards. अस्तु, यत्र तत्र यत्र अधिकवर्षा भवति तत्र शस्य श्यामला भवति। उत्तमम्। सस्यानि श्यामलानि भवन्ति। शस्यानि श्यामलानि भवन्ति। श्यामलानि अत्र विशेषणं सस्यानि इति कारणात् श्यामलानि इति भवन्ति। उत्तमम्। अनन्तरं यत्र शुचिः अस्ति तत्र लक्ष्मी अस्ति। उत्तमम्। यत्र शुचिः अस्ति तत्र लक्ष्मीः अस्ति। यत्र क्रोधं नास्ति तत्र शान्तिः अस्ति। उत्तमम्। यत्र वृक्षः अस्ति तत्र वर्षम् अस्ति। आम्, यत्र वृक्षः अस्ति तत्र वर्षा आगच्छति। यत्र रामः अस्ति तत्र आञ्जनेयः अस्ति। उत्तमम्। अस्तु, यत्र तत्र एवमेव यः सः न श्रूयते महोदय। अस्तु, यः सः या सा यत् तत् यत्र तत्र इति अभवत्। अन्यत् अवशिष्टं कानिचन सन्ति, वयम् अग्रे पठिष्यामः, श्वः पठिष्यामः। पठनानन्तरम् अस्माकं कार्यक्रमस्य समापनं कुर्मः। We will have closing ceremony tomorrow. So hope all you people are prepared for the closing ceremony. कृपया सर्वे सम्यक् रूपेण अभ्यासं कृत्वा आगच्छन्तु। अस्तु वा? ओम इति वदन्तु। आम् महोदय। आम् ओम। आङ्ग्लमाध्यमे ओके ओके इति वदामः खलु, संस्कृतमाध्यमे ओम इति। आगच्छन्तु। एकता मन्त्रः। का गायति अद्य? एकता मंत्रः का गायति? कृपया अनम्यूट। गाय महोदय। आम्, शैलजा महोदये गायन्तु। यं वैदिका मन्त्रदृशः पुराणा इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्देन विनिर्दिशन्ति शैवायमीशं शिव इत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तदार्हन्निति बौद्धजैना सत्श्रीयकालेति च सिक्खसन्तः शास्तेति केचित् प्रकृतिकुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारम् स एक एव प्रभुरद्वितीयः।
अत्र प्रयत्नं करोतु महोदय। स एक एव इति दीर्घं नास्ति। स एक एव स एक एव प्रभुरद्वितीयः। स एक एव प्रभुरद्वितीयः। धन्यवादः। अस्तु, अनन्तरं शान्तिमन्त्रः। माधवी, विद्या महोदय। अस्तु, सर्वे कृपया अनम्यूट कुर्वन्तु, शान्तिमन्त्रं पठामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु, सर्वे भद्राणि पश्यन्तु। मा कश्चित् दुःखभाग् भवेत्, मा मा कश्चित् भाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ शान्ति शान्ति शान्तिः। अस्तु, धन्यवादः। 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 श्वः पुनः मिलामः। अस्तु, धन्यवादः। सर्वेभ्यो धन्यवादः। धन्यवादः। धन्यवादः।